శ్రీ శ్యామల అష్టోత్తర శతనామవళి ఈ శ్యామలాదేవిని వేడుకున్న వారికి తప్పక సకల కోరికలు నెరవేరుతాయి సకల కార్యసిద్ధి జరుగుతుంది ఎంతో శక్తివంతమైన ఈ అష్టోత్తరాన్ని పఠించడం వలన విద్య ఉద్యోగం పెళ్ళి ఇలాంటివన్నీ సకల సమస్యలు తీరిపోయి అన్నిటి అందు విజయం సమకూరుతుంది శ్రీ శ్యామలాదేవి దశమహా విద్యలలో ఒకరుగా భావిస్తారు ఈ తల్లి అనుగ్రహం లభించిందంటే మనకు అష్టైశ్వర్యాలు సిద్ధించినట్లే ఈ తల్లి శ్యామలాదేవి యొక్క అష్టోత్తరాన్ని ప్రతినిత్యం పఠించడం లేదా వినుట వలన ఈ తల్లి అనుగ్రహం అతి శీఘ్రంగా పొందవచ్చు అన్ని కార్యాలు అన్ని ఆటంకాలు తొలగిపోయి అన్నిటి అందు విజయం సమకూరుతుంది మిత్రులకు श्यामला अष्टोत्तरशितनामावळि ॐ श्रीजगद्धात्र्यै नमः ॐ श्रीमातङ्गीश्वर्यै नमः ॐ श्रीश्यामलायै नमः ॐ श्रीजगदीशानायै नमः ॐ श्रीपरमेश्वर्यै नमः ॐ श्रीमहाकृष्णाय नमः ॐ श्री श्रभूषणसंयुताय नमः ॐ श्रीमहादेव्यै नमः ॐ श्रीमहेश्याय नमः ॐ श्रीमहादेवप्रियाय नमः ॐ श्री आदिशक्त्यै नमः ॐ श्रीमहाशक्त्यै नमः ॐ श्रीपराशक्त्यै नमः ॐ श्रीपरात्पराय नमः ॐ श्रीब्रह्मशक्त्यै नमः ॐ श्रीविष्णुशक्त्यै नमः ॐ श्रीशिवशक्त्यै नमः ॐ श्री अमृतेश्वरीदेव्यै नमः ॐ श्रीपरशिवप्रियायै नमः ॐ श्रीब्रह्मरूपायै नमः ॐ श्रीविष्णुरूपायै नमः ॐ श्रीशिवरूपायै नमः ॐ श्रीसर्वकामप्रधायै नमः ॐ श्रीसर्वसिद्धिप्रधायै नमः ॐ श्रीनृणां सर्वसम्पत्प्रधायै नमः ॐ सर्वराजवशङ्कर्यै नमः श्रीवशङ्कर्यै नमः ॐ श्रीनरवशङ्कर्यै नमः ॐ श्रीदेवमोहिन्यै नमः ॐ सर्वसत्त्वशङ्कर्यै नमः ॐ श्रीशाङ्कर्यै नमः ॐ श्रीवाग्देव्यै नमः ॐ श्रीसर्वलोकवशङ्कर्यै नमः ॐ श्रीसर्वाभीष्टप्रधायै नमः ॐ श्रीमातङ्गकन्यकायै नमः ॐ श्रीनीलोत्पल्लप्रख्यायै नमः ॐ श्रीमरकतप्रभायै नमः ॐ श्रीनीलमेघप्रतीकाशयायै नमः ॐ श्री, श्री इन्द्रनीलसमप्रभायै नमः ॐ श्रीचण्ढ्यादिदेव्यस्यै नमः ॐ श्रीदिव्यनारिवशङ्कर्यै नमः ॐ श्रीमातृसन्तुष्ट्यायै नमः ॐ श्रीजयायै नमः ॐ श्रीविजयायै नमः ॐ श्रीभूषिताङ्ग्यै नमः ॐ श्रीमहास्यामायै नमः ॐ श्रीमहारामायै नमः ॐ श्रीमहाप्रभाये नमः ॐ श्रीमहाविष्णुप्रियङ्कर्यै नमः श्रीसदाशिवमहप्रियायै नमः ॐ श्रीरुद्राण्यै नमः ॐ श्रीसर्वरूपाग्न्यै नमः ॐ श्रीकामेश्वर्यै नमः ॐ सुकश्यामायै नमः ॐ श्रीलघुश्यामायै नमः ॐ श्रीराजवस्यकराय नमः ॐ श्रीवीणाहस्ताय नमः ॐ श्रीगीतरायै नमः ॐ श्रीसर्वविद्याप्रदायै नमः ॐ श्रीशक्त्यादिपूजितायै नमः ॐ ओेदगीतायै नमः ॐ श्रीदेवगीताय नमः ॐ श्रीशङ्खकुण्डलसंयुक्तायै नमः ॐ श्रीबिम्भोष्ठे नमः ॐ श्रीरक्तवस्त्रपरिधानायै नमः ॐ श्रीगृहीतमधुपात्रिकायै नमः ॐ श्रीमधुप्रियाय नमः ॐ श्रीमधुमांसबलिप्रियायै नमः ॐ श्रीरक्ताक्षै नमः ॐ श्रीघूर्णमानाक्षे नमः ॐ श्रीस्मितेन्दुमुख्यै नमः ॐ श्रीसंस्तुतायै नमः ॐ श्रीकस्तूरीतिलकोपेतायै नमः ॐ श्रीचन्द्रशीर्षायै नमः ॐ श्रीजगन्मायायै नमः ॐ श्रीमहालक्ष्मी नमः ॐ कदम्बवना संस्थितायै नमः ॐ श्रीमहाविद्यायै नमः ॐ श्रीस्तनभारविराजितायै नमः ॐ श्रीहरहर्यादिसंस्तुत्यायै नमः ॐ श्रीस्मितास्यायै नमः ॐ श्रीपुंसाकल्याणनादायै नमः ॐ श्रीकल्याण्यै नमः ॐ श्रीकमलायै नमः ॐ श्रीमहारादिद्रंससंहात्यै नमः ॐ श्रीमहापातकदाहिन्यै नमः ॐ श्रीनृणां महाज्ञानप्रदायै नमः ॐ श्रीमहासौन्दर्यतायै नमः ॐ श्रीमहामुक्तिप्रदायै नमः ॐ श्रीवाण्यै नमः ॐ श्रीपरञ्ज्योतिस्वरूपिण्यै नमः ॐ चिदानन्दात्मिकायै नमः ॐ श्री आलक्ष्मीविरासिन्यै नमः ॐ श्रीनित्यां भक्ताभयप्रदायै नमः ॐ श्री आपन्नाशिन्यै नमः ॐ श्रीसहस्रस्राक्षी नमः ॐ श्रीसहस्रभुजधारिण्यै नमः ॐ श्रीमह्याशुभप्रधायै नमः ॐ भक्तानां मङ्गलप्रधायै नमः ॐ श्री अशुभसंहात्यै नमः ॐ श्रीभक्ताष्टैश्वर्यतायै नमः ॐ श्रीदेव्यै नमः ॐ श्रीमुखरञ्जन्यै नमः श्रीजगन्मात्रे नमः ॐ श्री सर्वनायिकायै नमः ॐ श्रीपरापरकलायै नमः ॐ श्रीपरमात्मप्रियायै नमः ॐ श्रीराजमातङ्ग्यै नमः इति श्री श्यामलाष्टोत्तरशेतनामावळी सम्पूर्णम् ॐ श्रीमात्रे नमः ॐ सर्वे जना सुखिरो भवन्तु समस्तलोकासुखिरो भवन्तु ॐ शान्ति शान्ति शान्तिः